ओम शुक्लां प्रधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये ज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। निधाय हृदविश्वेशं विधाय गुरुवन्दनं बालानां सुखबोधाय क्रियते तर्कसङ्ग्रहः अखिलागमसञ्चारि श्रीकृष्णाख्यं परं महाध्यात्वा गोवर्धनसुधीस्तनुते न्यायबोधिनीम्। पूर्वस्मिन् पाठे तत्र व्यतिरेकव्याप्तेः स्वरूपं कथं भवति इति चिन्तितमासीत्। तत्र पठितं यथा वह्निमान् धूमादित्यत्रैव नाम इदं सर्वं किमर्थमागतम् इत्युक्तौ हेतोः लिङ्गं त्रिविधम् इत्यारब्धम्। तत्र अन्वयव्यतिरेकी केवलान्वयी केवलव्यतिरेकी चेति इति आरभ्य आसीत्। तर्हि तत्र अन्वयव्याप्तिः एवं व्यतिरेकव्याप्तिश्च यस्मिन् हेतौ विद्यते सः हेतुः अन्वयव्यतिरेकी इत्युक्तम्। अन्वयव्याप्तिर्नाम व्यापकसामानाधिकरण्यम् इति जातम्। व्यतिरेकव्याप्तिर्नाम का इति। तत्र आदौ व्यतिरेकः नाम अभावः। कयोरभावः? प्रकृते साध्याभाव हेत्वोः अभावः नाम साध्याभाव हेत्वभावयोः मध्ये तत्र भवति। तथा च यत्र यत्र वह्न्यभावः, यत्र वह्निर्नास्ति जलह्रदादौ तत्र धूमोऽपि नास्ति इत्यतः तत्र वह्न्यभाव धूमाभावयोः उभयोर्मध्ये विद्यमानः इति तत्र उक्तम्। किन्तु व्याप्तिर्नाम हेतौ खलु विद्यते, हेतौ खलु व्याप्तिः अपेक्षिते। प्रकृते तु वन्यभाव व्यापकत्वं धूमाभावे इति एतावत्पर्यन्तमेव उक्तमासीत्। तथा च यत्र यत्र वह्निर्नास्ति तत्र धूमोऽपि नास्ति यथा महाह्रदः इति व्यतिरेकव्याप्तिः इति मूलस्य विवरणं यदा दत्तं तथा किमुक्तं यत्र वह्न्यभावः तत्र धूमाभावः इति यत्र पदवीप्सया वह्न्यभाववति यावति धूमाभावग्रहणे यावत्तस्य व्यापकत्वपरतया धूमाभावे वह्न्यभावव्यापकत्वं लभ्यते इति उक्तम्। तथा च धूमाभावे वह्न्यभावव्यापकत्वं लभ्यते इत्युक्तम्। वन्यभावे धूमाभाव व्याप्यत्वं च लभ्यते। भवतु वन्यभावे इदानीं व्याप्यत्वं खलु यत्र विद्यते सा भवति, सः हेतुर्भवति। व्याप्यत्वं कुत्र? यत्र यत्र धूमः तत्र वह्निः इत्युक्तौ तत्र व्याप्तिः कुत्र विद्यते? धूमे विद्यते। अतः धूमः व्याप्यः इत्युच्यते। तर्हि प्रकृते तु व्याप्यत्वं कुत्र विद्यते? वह्न्यभावे विद्यते। किन्तु धूमः व्यतिरेकी हेतुः कथं भवति इत्याशङ्का भवति। अतः वन्यभावे विद्यमाना व्याप्यता नाम अथवा व्याप्यत्वं, वन्यभावे विद्यमानं व्याप्यत्वम् अस्माभिः धूमपर्यन्तम् आनीयते। तत् कथमुच्यते इति उच्यते अत्र। वन्यभावनिष्ठ व्याप्यत्वं च, वन्यभावनिष्ठ व्याप्यत्वं नाम वन्यभावे विद्यमानं व्याप्यत्वम् इदं स्वाश्रय वन्यभाव व्यापकीभूताभाव प्रतियोगित्वसम्बन्धेन धूमनिष्ठतया इति उच्यते। किमपि नास्ति, स्वशब्देन व्याप्यता ग्राह्या व्याप्यता, स्वं व्याप्यत्वं, स्वाश्रयः वह्न्यभावः। किमर्थं? यत्र यत्र वह्न्यभावः तत्र धूमाभावः इति अस्माभिर्व्याप्तिरुक्ता। अतः व्याप्यता कुत्र अस्ति? यत्र यत्र इत्यारभ्य यस्य ग्रहणं क्रियते सः व्याप्यः भवति इति वक्तुं शक्यते। यत्र यत्र धूमः तत्र अग्निः इत्युच्यते चेत् धूमः व्याप्यः, धूमे व्याप्यता। यत्र यत्र वह्निर्नास्ति अथवा यत्र यत्र वह्न्यभावः तत्र धूमाभावः इत्युच्यते चेत् वह्न्यभावे व्याप्यता। अतः स्वशब्देन व्याप्यता स्वीकार्या। स्वाश्रयः वह्न्यभावः, वह्न्यभावस्य व्यापकीभूतः अभावः कः? धूमाभावः। अतः व्यापकीभूत अभावः धूमाभावः तत्प्रतियोगित्वं धूमे इत्यतः स्वाश्रय व्यापकीभूताभाव प्रति स्वाश्रयः यः वह्न्यभावः तादृशवन्यभावस्य व्यापकीभूतः यः भावः धूमाभावः तत्प्रतियोगित्वं धूमे इत्यतः वन्यभावे विद्यमानां व्याप्यताम् अस्माभिः अत्र किम् आनीतवन्तः, तथा च कुत्र? धूमे आनीतवन्तः। इत्येवं रीत्या स्वाश्रय व्यापकीभूताभाव प्रतियोगित्वसम्बन्धेन तदेव उच्यते। वन्यभावनिष्ठ व्याप्यत्वं च स्वाश्रय स्वाश्रय वन्यभाव व्यापकीभूताभाव प्रतियोगित्वसम्बन्धेन धूमनिष्ठतया धूमे विद्यते इत्यतः धूमनिष्ठतया गृह्यते इति व्यतिरेकव्याप्तिमत्वेन एवं रीत्या व्यतिरेकव्याप्तिः धूमे आनीता। व्यतिरेकव्याप्तिमत्वेन
अन्वयव्याप्तिमत्वेन च अन्वयव्याप्तिमत्वं कथमस्ति इति पूर्वमुक्तं व्यापकसामानाधिकरण्यम् अन्वयव्याप्तिः सच्च धूमे अस्ति इत्युक्तम्। अतः अन्वयव्याप्तिमत्वेन च अन्वयव्यतिरेकित्वेन गीयते। कः धूमः वह्निसाध्यकः धूमः हेतुः सः अन्वयव्यतिरेकी भवति। तर्हि इदानीं व्यतिरेकव्याप्तेः आकारः कः? यथा अन्वयव्याप्तेः आकारः नाम कथमुच्यते? व्यापकसामानाधिकरण्यम्। इदम् अन्वयव्याप्तेः इयं भवति किम् एवं स्वरूपं भवति। तद्वद् व्यतिरेकपरामर्शाकारश्च कथं भवति इत्युक्तौ वह्न्यभावव्यापकीभूताभावप्रतियोगी धूमवान् पर्वतः। परामर्शः इदानीम् अन्वयव्याप्तिस्थले परामर्शः कथं भवति इत्युक्तौ वह्निव्याप्य धूमवान् पर्वतः इति उक्तं खलु। तद्वत् प्रकृते वह्न्यभावव्यापकीभूताभावप्रतियोगी धूमवान् पर्वतः। व्यतिरेकव्याप्तिविषयकः परामर्शः कथं भवति? वह्न्यभावव्यापकीभूताभावप्रतियोगी धूमवान् पर्वतः इत्येवं रीत्या अत्र भवति। तदेव उच्यते परामर्शाकारश्च वह्न्यभाव व्यापकीभूताभाव प्रतियोगी धूमवान् पर्वतः इत्याकारको बोध्यः। अत्र पश्यन्तु, पूर्वं यदा व्याप्तेः स्वरूपमुक्तं तदा किमुक्तं? पक्षनिष्ठ विशेष्यता निरूपित हेतुनिष्ठ प्रकारता निरूपित व्याप्तिनिष्ठ प्रकारता निरूपकत्वे सति ज्ञानत्वम् इति परामर्शस्य लक्षणमुक्तम्। इदं सर्वमत्र अस्ति। व्याप्तिस्थले पूर्वम् अन्वयव्याप्तिरासीत्, इदानीं व्यतिरेकव्याप्तिरानीता। सा च व्यतिरेकव्याप्तिः कीदृशी? साध्याभावव्यापकीभूताभावप्रतियोगित्वरूपा। अतः पर्वतनिष्ठ विशेष्यता निरूपित धूमनिष्ठ प्रकारता निरूपित व्यतिरेकव्याप्तिनिष्ठ प्रकारताशालि ज्ञानं भवति। इदं किं? वन्यभाव व्यापकीभूताभाव प्रतियोगी धूमवान् पर्वतः इत्याकारकं ज्ञानं तादृशं भवति इत्यतः अस्य परामर्शत्वं घटते। अनेन च पर्वतो वह्निवान् इत्यनुमितिर्जायते इति वक्तुं शक्यते। अतः एतावत्पर्यन्तं प्रथम लिङ्गभेदः नाम हेतोः विशेषः यः अस्ति तस्य निरूपणं जातम्। एतदुत्तरं किमुक्तं? लिङ्गं त्रिविधम् अन्वयव्यतिरेकी केवलान्वयी केवलव्यतिरेकी चेति इति लिङ्गं त्रिविधम् इत्युक्तम्। इदानीम् अन्वयव्यतिरेकिणः हेतोः निरूपणं कृतम्। इदानीं केवलान्वयी हेतोः निरूपणं क्रियते। अन्वयमात्रव्याप्तिकं केवलान्वयी। अन्वय मात्रव्याप्तिकं केवलान्वयी नाम यत्र हेतौ केवलम् अन्वयव्याप्तिरेव सम्भवति, व्यतिरेकव्याप्तिर्न सम्भवति, सः हेतुः केवलान्वयी हेतुः भवति इत्यर्थः। तस्यैव इदानीं निर्वचनं क्रियते। केवलान्वयिनः लक्षणमाह अन्वयेति। व्यतिरेकव्याप्तिशून्यत्वे सति अन्वयव्याप्तिमत्वं केवलान्वयित्वं। यथा रूपलक्षणस्थले चक्षुर्मात्रग्राह्यो गुणो रूपम् इत्युक्तं, तत्र मात्रपदेन इतरस्य व्यवच्छेदः इति नाम चक्षुर्भिन्नेन्द्रियजन्यप्रत्यक्षाविषयत्वम् इतिवत् प्रकृते केवलशब्दप्रयोगात् केवलान्वयव्याप्तिर्विद्यते इत्यस्य कः आशयः? व्याप्तिस्तु द्विविधा। अन्वयव्याप्तिः व्यतिरेकव्याप्तिरिति व्याप्तिर्द्विविधा। तर्हि केवलम् अन्वयव्याप्तिरेव विद्यते इत्यस्य अर्थः कः? व्यतिरेकव्याप्तिर्न विद्यते इत्यर्थः। अतः तदेव वदति किमिति? व्यतिरेकव्याप्तिशून्यत्वं। व्यतिरेकव्याप्तिशून्यत्वं नाम व्यतिरेकव्याप्तिराहित्यम् अथवा व्यतिरेकव्याप्तेरभावः। तथा च व्यतिरेकव्याप्त्यभाववत्वे सति अन्वयव्याप्तिमत्वम्। अन्वयव्याप्तिः यत्र विद्यते सः हेतुः केवलान्वयी भवति। अतः केवलान्वयिनः हेतोः लक्षणं किं? केवलान् व्यतिरेकव्याप्तिशून्यत्वे सति अन्वयव्याप्तिमत्वं केवलान्वयित्वम्। इदमेव केवलान्वयी हेतोः लक्षणं भवति। अथवा अन्यदपि व्याख्यानमस्ति। केवलान्वयित्वं नाम केवल अन्वयी। अन्वयित्वं नाम केवलान्वय साध्यकत्वं केवलान्वयित्वम् अथवा केवलान्वयि साध्यकत्वं केवलान्वयित्वं। केवलान्वयिनः एव पदार्थस्य नाम यस्य पदार्थस्य केचन पदार्थाः केवलान्वयिनः भवन्ति इत्युच्यते।
इदानीं पूर्वं व्यतिरेकः नाम कः इत्युक्तौ अभावः इत्युक्तम्। अतः अन्वयः नाम कः भावः। तथा च यस्य पदार्थस्य भावः एव अस्ति अभावः नास्ति, नाम यस्य पदार्थस्य अभावः न प्रसिद्ध्यति सः पदार्थः केवलान्वयी, केवलं तस्य अन्वयः एव सत्ता एव भवति, तदभावः कदापि न प्रसिद्ध्यति। एतादृशः भवति केवलान्वयी पदार्थः। तथा च केवलान्वयिनः पदार्थस्य यस्यामनुमितौ साध्यत्वम् अभिप्रेतं सा अनुमितिः केवलान्वयी साधिका भवति। तादृश केवलान्वयी साध्यं यः हेतुः साधयति सः केवलान्वयी हेतुः इति प्रकृते व्याख्यानान्तरं क्रियते। अथवा केवलान्वयी साध्यकत्वं तत् किं केवलान्वयित्वं, केवलान्वयित्वं केवलान्वयी साध्यकत्वम् इत्युच्यते। तर्हि इदानीं तर्हि केवलान्वयित्वं नाम किम् इति प्रश्नः भवति। तस्य निरूपणम् अग्रे क्रियते। एतच्च लक्षणं हेतोः व्यतिरेकित्वेपि संगच्छते। नाम इदं लक्षणं केवलान्वयी साध्यकत्वम् इति इदं लक्षणं व्यतिरेकि हेतोरपि लक्षण हेतोः व्यतिरेकित्वेपि, नाम हेतोः व्यतिरेकित्वं नाम किं, यस्य अभावः प्रसिद्ध्यति सः भवति व्यतिरेकी। नाम व्यतिरेकः अस्य अस्ति इति व्यतिरेकी, नाम यस्य अभावः प्रसिद्ध्यति, यस्य व्यतिरेकः प्रसिद्ध्यति सः प्रतियोगी व्यतिरेकी। घटस्य अभावः प्रसिद्ध्यति इत्यतः घटः व्यतिरेकी। लक्षणं हेतोर्व्यतिरेकित्वेपि संगच्छते। साध्यस्य केवलान्वयित्वादेव व्यतिरेक। इदानीं पश्यन्तु, किमर्थं नाम केवलान्वयी साध्यकस्थले व्यतिरेकव्याप्तिः कुतो न प्रसिद्ध्यति इति चिन्तनीयं। किमपि नास्ति। इदानीं व्यतिरेकव्याप्तिर्नाम का इत्युक्तौ साध्याभाव व्यापकीभूत अभाव प्रतियोगित्वम् इत्युक्तम्। अतः अभाव घटिता व्यतिरेक व्याप्ति एवं खलु। साध्याभाव व्यापकीभूताभाव प्रतियोगित्वम् द्वेधा, नाम साध्यस्यापि अभावः अपेक्षते हेतोरप्यभावः अपेक्षते। इदानीं साध्यं मया यदा केवलान्वयी इत्युच्यते तदा किं भवति, साध्यस्य अभावः एव न प्रसिद्ध्यति। अतः साध्याभाव व्यापकत्वादि घटिता व्यतिरेक व्याप्तिरपि न प्रसिद्ध्यति इत्यतः तत्र हेतौ, नाम केवलान्वयी साध्यं यः हेतुः साधयितुं तत्र अभीप्सितः सः तस्मिन् हेतौ साध्याभाव घटिता क्षम्यतां साध्याभाव घटिता व्यतिरेक व्याप्तिः नैव प्रसिद्ध्यति। साध्यस्य केवलान्वयित्वादेव व्यतिरेकव्याप्तेरभावात् अन्वयमात्रव्याप्तिकं केवलान्वयी इति मूलोक्तलक्षणम् उपपन्नम्। अन्वयमात्रव्याप्तिकत्वं यस्मिन् हेतौ विद्यते। इदानीं किमपि नास्ति। इदं सर्वं किमर्थं विवरणं दीयते इत्युक्तौ मूले तु अन्वयमात्रव्याप्तिकं लिङ्गं केवलान्वयी इत्युक्तं। नाम यस्मिन् हेतौ अन्वयव्याप्तिरेव विद्यते व्यतिरेकव्याप्तिर्न विद्यते सः हेतुः केवलान्वयी इति खलु उक्तः। भवता तु इदानीं केवलान्वयित्वं नाम केवलान्वयी साध्यकत्वम् इत्युच्यते इत्यनयोः भेदः अस्ति खलु इति आशङ्कायाम् उच्यते। यदि केवलान्वयी साध्यकत्वम् इत्युच्यते तदा मूलोक्तलक्षणस्य अथवा मूलोक्तेः विरोधः न संभवति। किमर्थं, यदि साध्यं केवलान्वयी भवति तदा साध्याभावः एव न प्रसिद्ध्यति इत्यतः तद्घटिता व्यतिरेकव्याप्तिर्न संभवति इत्यतः व्यतिरेकव्याप्तिशून्यत्वे सति अन्वयव्याप्तिमत्वम् इति यत् केवलान्वयित्वं मूले अभिप्रेतं तदपि उपपद्यते एव इत्यतः मूलोक्तेः विरोधो नास्ति इत्यतः केवलान्वयित्वं नाम केवलान्वयी साध्यकत्वम् इत्यपि वक्तुं शक्यते इति अत्र उच्यते। तर्हि एतावत्पर्यन्तम् आगतम्। इदानीं तत्र प्रश्नः भवति केवलान्वयित्वं नाम किम् इति। केवलान्वयित्वं नाम यस्य अभावः न प्रसिद्ध्यति सः केवलान्वयी इत्यस्य कोऽर्थः, अत्यन्ताभाव अप्रतियोगित्वं केवलान्वयित्वम् इति वक्तुं शक्यते। अभावः नाम अत्यन्ताभावः, यस्य पदार्थस्य नास्ति इति प्रतीतिर्न भवति।
प्रथमं तादृशपदार्थः कः भवेत् इति चिन्तयामः। तत्र अभिधेयत्वं, प्रमेयत्वं, ज्ञेयत्वम् इत्यादिकं केवलान्वयी पदार्थाः भवन्ति इत्युच्यते। इदानीं पश्यन्तु, न्यायनयानुरोध अथवा इदानीं तर्कसङ्ग्रहानुरोधेन कति पदार्थाः इत्युक्तौ सप्तपदार्थाः, नाम जगदिदं सप्तधा विभक्तम्। विद्यन्ते चेत् जगति सप्तैव पदार्थाः विद्यन्ते इति खलु तस्य आशयः। तर्हि सप्तस्वपि पदार्थेषु विद्यमानः साधारणः धर्मः कथं भवति, कः भवेत् इत्युक्तौ अभिधेयत्वम्। अभिधा नाम संज्ञा, नाम अथवा नाम इति वा वक्तुं शक्यते। नाम यस्य कस्यापि यत्किञ्चित् शब्देन बोध्यत्वमस्ति, इदमेव अभिधेयत्वम्। इदं सर्वस्य अस्ति। प्रमेयत्वं, प्रमा नाम ज्ञानविशेषः, प्रमा तद्विषयत्वं। ज्ञेयत्वं नाम ज्ञानविषयत्वं। सर्वेपि पदार्थाः यस्मिन् कस्मिंश्चिदपि ज्ञाने विषयाः भवितुम् अर्हन्ति वा न वा? अर्हन्ति। इत्यतः सर्वेष्वपि पदार्थेषु ज्ञेयत्वमस्ति। प्रमेयत्वं नाम प्रमाविषयत्वं, तदप्यस्ति। अभिधेयत्वमस्ति, यस्य सर्वस्यापि केनचित् शब्देन वाच्यत्वमस्ति। अभिधा नाम संज्ञा, नाम च अस्ति एव। अत एव खलु सप्तपदार्थाः के ते द्रव्य गुण कर्म सामान्य विशेष समवायाभावाः इत्यनेन तेषां नामान्येव खलु अस्माभिरुच्यते। इति कृत्वा तत्र अस्ति एव अभिधेयत्वमपि। इत्यतः तेषु सर्वेष्वपि कश्चन धर्मः विद्यते यस्य अभावः न प्रसिद्ध्यति। इदानीं जगति विद्यमानेषु सर्वेष्वपि पदार्थेषु विद्यते अयं धर्मः अभिधेयत्वमिति इति मया यदा उच्यते, तर्हि तस्य अभावः कदाचित् लोके प्रसिद्ध्यति वा? यदा घटः अस्ति, घटः नाम भूतले अस्ति, भूतले अस्ति इत्युक्तौ अन्यत्र नास्ति इत्यर्थः। अतः तस्य अभावः प्रसिद्ध्यति। किन्तु अयञ्च धर्मः, अभिधेयत्वादि धर्मः सर्वत्र अस्ति इत्युच्यते इत्यतः तस्य अत्यन्ताभावः एव न प्रसिद्ध्यति। अतः अत्यन्ताभाव अप्रतियोगित्वम्, घटस्य तु अत्यन्ताभावः प्रसिद्ध्यति इत्यतः तस्य अत्यन्ताभाव प्रतियोगित्वमेव अस्ति, न तु अप्रतियोगित्वम्। किन्तु अभिधेयत्वादि धर्माणाम् अत्यन्ताभाव प्रतियोगित्वं नास्ति, तदेव अत्यन्ताभाव अप्रतियोगित्वम् इत्यनेन उच्यते। अतः अत्यन्ताभाव अप्रतियोगित्वं केवलान्वयित्वम् इति तस्य लक्षणमुक्तम्। किन्तु एवं रीत्या उच्यते चेत् कश्चन क्लेशः अस्ति। आकाशाभावः एवं संयोगाभावः, अनयोरपि केवलान्वयित्वम् इष्यते। इदं किञ्चित् नूतनं भवति। किमर्थम् इत्युक्तौ, इदानीम् आकाशाभावः, आकाशाभावः अस्ति वा न वा? किं भाति? రామకృష్ణ గారు ఏమైనా చెప్పగలరా? सुब्रह्मण्यम, आकाशः विभुपदार्थः खलु, अतः आकाशाभावः नास्ति। आकाशाभावः नास्ति वा? नाम आकाशाभावः नास्ति इत्युक्तौ आकाशः अस्ति इत्याशयः। आम्, आकाशः अस्ति वा? अस्ति। कुत्र अस्ति? सर्वत्र अस्ति खलु। अस्ति वा? अस्ति इति यदा उच्यते तदा वृत्तित्वम् उच्यते। वृत्तित्वम् अस्ति वा आकाशस्य? नास्ति। सम्बद्धत्वम् अन्यत्, वृत्तित्वम् अन्यत्। अतः सम्बद्धत्वम् अस्ति, वृत्तित्वं नास्ति आकाशस्य। अतः आकाशः अवृत्तिः पदार्थः इत्युच्यते। अतः आकाशः, आकाशाभावः केवलान्वयः। आकाशः कुत्रापि नास्ति, नास्ति इति न इत्यस्य वृत्तिः न भवति इत्याशयः। अतः आकाशाभावः सर्वत्र विद्यते। अतः आकाशाभावः केवलान्वयी भवति। नाम आकाशाभावस्य अभावः इति कदापि नास्ति। इदं किञ्चित् नूतनमेव अस्ति, किन्तु
किञ्चित् विचारणीयं तत्र वृत्तित्वम् इति भिन्नं सम्बद्धत्वम् इति भिन्नं वृत्तित्वं नाम एवं हस्तस्य उपरि हस्तः अस्ति चेत् वृत्तित्वं सम्बद्धत्वं नाम एवम् अस्ति चेदपि सम्बद्धत्वम् इदमपि सम्बद्धत्वम् इति अपि वक्तुं शक्यते किन्तु वृत्तित्वं नाम एकस्य उपरि अपरस्य विद्यमानता यदा भवति तदानीमेव वृत्तित्वम् आकाशस्य तादृशी स्थितिर्नास्ति अतः आकाशाभावः केवलान्विन आकाशाभावः सर्वत्र विद्यते एवं संयोगाभावोऽपि तादृश एव यत्र संयोगः अस्ति तत्रैव संयोगाभावः पूर्वमागतम् अव्याप्यवृत्तित्वम् इत्यागतं खलु पूर्वपक्षव्याप्तेः कथनवेलायाम् उक्तम् यस्मिन् अधिकरणे इदानीं वृक्षः अस्ति वृक्षे अग्रे कपिरस्ति चेत् अग्रे कपिसंयोगः अस्ति मूले कपिसंयोगः नास्ति तर्हि यस्मिन् अधिकरणे संयोगः अस्ति तस्मिन्नेव अधिकरणे संयोगाभावो नास्ति चेत् अन्यत्र नास्ति इति वक्तुं शक्यते वा नाम सर्वत्र अस्ति यस्मिन् अधिकरणे प्रतियोगी विद्यते तत्रैव यदि तस्य अभावः अस्ति तर्हि किं जातं तस्य अभावः अन्यत्र सुतरां विद्यते चेत् अभावस्य प्रतियोगिना सममेव विरोधः भवति किन्तु प्रतियोग्यधिकरणे एव सः अस्ति चेत् अन्यत्र तु सुतरां सम्भवति इत्यतः अनयोः द्वयोरपि केवलान्वयित्वम् इष्टं किन्तु अत्यन्ताभाव प्रतियोगित्वमेव एतेषाम् अस्ति खलु इति भवति शङ्का इत्यतः अव्याप्तिः इत्युच्यते अतः केवलम् अत्यन्ताभावाप्रतियोगित्वं न हि केवलान्वयित्वम् अपि तु स्वविरोधि वृत्तिमदत्यन्ताभावाप्रतियोगित्वं केवलान्वयित्वम् इत्युच्यते स्वविरोधि वृत्तिमदत्यन्ताभावाप्रतियोगित्वम् अभावे वृत्तिमत्वम् एवं किं विरोधित्वं स्वविरोधित्वं नाम प्रतियोगी विरोधित्वम् इति द्वयमपि निवेश्यते अतः आकाशाभावस्य अथवा संयोगाभावस्य वा ग्रहणं न सम्भवति किमर्थम् आकाशाभावः वृत्तिमदत्यन्ताभावः नास्ति एवमेव केवल संयोगाभावः विरोधी न भवति यतः प्रतियोगी समानाधिकरणः अतः स्वविरोधि वृत्तिमदत्यन्ताभाव अप्रतियोगित्वस्यैव तदर्थत्वात् आकाशाभावे अव्याप्तिवारणाय वृत्तिमत्वं संयोगाभावे अव्याप्तिवारणाय विरोधित्वम् इत्येक निर्वचनम् एकविध निर्वचनम् अपरं भवति एकजातीय संबंधेन सर्वत्र विद्यमानत्वं केवलान्वयित्वम् यथा इदानीम् अभिधेयत्वम् इत्यादिकम् उक्तं तत्र स्वरूपसम्बन्धेन अभिधेयत्वं सर्वत्र विद्यते एवमेव ज्ञेयत्वं प्रमेयत्वमपि अतः एकजातीय संबंधेन नाम सजातीय संबंधेन सर्वत्र विद्यमानता इति इदमेव केवलान्वयित्वं नाम इति नवीनाः वदन्ति अतः इदानीं केवलान्वयित्वं नाम किं केवलान्वयि साध्यकत्वम् अथवा केवलम् अन्वयव्याप्तिरेव विद्यते व्यतिरेकव्याप्तिर्नास्ति यस्मिन् हेतौ सः हेतुः केवलान्वयी यथा तदेव उच्यते पश्यन्तु यथा घटः अभिधेयः प्रमेयत्वात् पटवत् घटः अभिधेयः अभिधेयः नाम अभिधा विषयः किमर्थं प्रमेयत्वात् पटवत् अत्र पश्यन्तु अभिधेयत्वं पूर्वोक्तं केवलान्वयतः केवलान्वयि साध्यकत्वम् इत्यपि वक्तुं शक्यते अथवा प्रमेयत्वरूपहेतौ अत्र किं साध्याभावघटिता व्यतिरेकव्याप्तिर्न संभवति अभिधेयत्वस्य केवलान्वयित्वात् अतः साध्याभावव्यापकी भूताभाव प्रतियोगित्वमिति व्यतिरेकव्याप्तिरपि न संभवति इत्यतः अत्र व्यतिरेकव्याप्तिशून्यत्वे सति अन्वयव्याप्तिमत्वम् इति इदम् एतादृशं केवलान्वयित्वम् अस्ति इत्यतः न दोषः सर्वस्यापि प्रमेयत्वाद् अभिधेयत्वाच्च तदेव उच्यते किं प्रमेयत्वाभिधेयत्वयोः व्यतिरेकव्याप्तिर्नास्ति किमर्थं सर्वस्यापि प्रमेयत्वाद् अभिधेयत्वाच्च सर्वस्यापि नाम सर्वस्य जगतः अभिधेयत्वं प्रमेयत्वम् इति इदं धर्मद्वयमपि तत्र विद्यते इत्यतः केवलान्वयित्वात् इति जातम् अनन्तरं भवति केवलव्यतिरेकी इति इदं परश्वः पठामः